श्रीमते रामानुजाय नमः। अस्मद्गुरुभ्यो नमः। పొదుతనియన్లు ఓం శ్రీశైలేశదయాపాత్రం ధీభక్త్యాదిగుణార్ణవం యతీంద్రం ప్రవణం వందే రమ్యజామాతరం మునిం లక్ష్మీనాథసమారంభాం నాదయామునమధ్యమాం अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां यो नित्यमच्युतपदाम्बुजयुग्मरुक्मा व्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरो भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। मातापिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य नः कुलपतेव कुलाभिरामं श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना। भूतं सरश्च महदाह्वय भट्टनादा श्रीभक्तिसारकुलशेखरयोगिवाहान् भक्ताङ्घ्रिरेणुपरकालयतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यं। श्री आचार्य दिव्यतिरुवडिगळे शरणम्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। सम्प्राप्ते सन्निहिते काले सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति डुक्रं करणे नहि नहि रक्षति डुक्रं करणे। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। मूढजहीः धनागमतृष्णां कुरु सद्बुद्धिं मनसि वितृष्णां यल्लभसे निज कर्मोपतं यल्लभसे निज कर्मोपतं वित्तं तेन विनोदयचित्तं। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। नारीस्तनभरनाभिदेशं दृष्ट्वा मागा मोहावेशम् एतन्मां सवसादिविकार मनसि विचिन्तय वारं वारं मनसि विचिन्तय वारं वारं। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। नलिनीदलगतजलमतितरलं तद्वज्जीवित अतिशयचपलं
वेद्ये व्याधि अभिमानग्रस्त लोकं शोकहतं च समस्तं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते यावद्वेत्तोपार्जनशक्तः तावन्निजपरिवारो रक्तः यावद्वित्तोपार्जनशक्तः तावन्निजपरिवारो रक्तः पश्चाज्जीवति जर्जरदेहे पश्चाज्जीवति जर्जरदेहे वार्तां कोऽपि न प्रोच्यति गेहे वार्तां कोऽपि न प्रोच्यति गेहे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते यावत् पवनो निवसति देहे तावत् प्रोच्यति कुशलं गेहे यावत् पवनो निवसति देहे तावत् प्रोच्यति कुशलं गेहे गतवति वायौ देहापाये गतवति वायौ देहापाये भार्या बिभ्यति तस्मिन् काये भार्या बिभ्यति तस्मिन् काये भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते बालस्तावत् क्रीडाशक्तः तरुणस्तावत् तरुणीशक्तः वृद्धस्तावत् चिन्ताशक्तः परमे ब्रह्मणि कोऽपि न शक्तः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते काते कान्ता कस्ते पुत्रः संसारोऽयमतीव विचित्रः कस्य त्वं वा कुतयातः कस्य त्वं वा कुतयातः तत्त्वं चिन्तय तदिह प्रातः तत्त्वं चिन्तय तदिह प्रातः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सत्सङ्गत्वे निस्सङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलतत्वं निश्चलतत्वे जीवन्मुक्तिः निश्चलतत्वे जीवन्मुक्तिः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते वयसि गते कः कामविकारः शुष्के नीरे कः कासारः क्षीणे वित्ते कः परिवारो क्षीणे वित्ते कः परिवारो ज्ञाते तत्त्वे कः संसारः ज्ञाते तत्त्वे कः संसारः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते मा कुरु धनजन यौवनगर्वं हर
हरतिनिमेषात् काल सर्वं मा गुरुधनजन यौवनगर्वं हरतिनिमेषात् काल सर्वं मायामयमिदम् अखिलं हित्वा मायामयमिदम् अखिलं बुद्ध्वा ब्रह्मपदं त्वं प्रविश विदित्वा ब्रह्मपदं त्वं प्रविश विदित्वा भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छाप्यायुः तदपि न मुञ्चात्यासावायुः तदपि न मुञ्चात्यासावायुः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते काते कान्ता धनगतचिन्ता वातुलकिं तव नास्ति नियन्ता त्रिजगति सज्जन सङ्गतिरेका भवति भवार्णव तरणे नौका भवति भवार्णव तरणे नौका भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते जटिलो मुण्डी लुञ्चितकेशः काषायाम्बर बहुकृतवेषः जटिलो मुण्डी लुञ्चितकेशः काषायाम्बर बहुकृतवेषः पश्यन्नपि च न पश्यति मूढो उदरनिमित्तं बहुकृतवेषः उदरनिमित्तं बहुकृतवेषः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते अङ्गं गलितं फलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चात् आशापिण्डं तदपि न मुञ्चात् आशापिण्डं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते अग्रे वह्निः पृष्ठे भानुः रात्रौ चुबुकसमर्पितजानुः करतलपेक्षा स्तरुतलवासः तदपि न मुञ्चात् आशापाशः तदपि न मुञ्चात् आशापाशः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवा दानं ज्ञानविहीनः शर्वमतेन मुक्तिं न भजति जन्मशतेन मुक्तिं न भजति जन्मशतेन भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सुरमन्दिरतरु मूलनिवास
वासः शय्याभूतलम् अजिनं वासः सुरमन्दिरतरुमूलनिवासः शय्याभूतलम् अजिनं वासः सर्वपरिग्रह भोगत्यागः सर्वपरिग्रह भोगत्यागः कस्य सुखं न करोति विरागः कस्य सुखं न करोति विरागः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भगवद्गीता किञ्चिदधीता भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिकापीता भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिकापीता सकृदपि येन मुरारिसमर्चा सकृदपि येन मुरारिसमर्चा क्रियते तस्य यमेन न चर्चा क्रियते तस्य यमेन न चर्चा भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनं पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते रत्याचर्पटविरचितकन्तः पुण्यविवर्जितपन्दः योगी योगनियोजितचित्तो रमते बालोन्मत्तवदेव भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते कस्त्यं कोऽहं कुतायातः कामे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारं कस्त्यं कोऽहं कुतायातः कामे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारं भज गोविन्दं
गोविन्दं भज मूढमते त्वयि मयि चाप्यत्रैको विष्णुः व्यर्थं कुप्यसि मय्यसहिष्णुः भवसमचित्तः सर्वत्र त्वं वाञ्छस्य चिराद्यदि विष्णुत्वं वाञ्छस्य चिराद्यदि विष्णुत्वं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोदा सृजभेदाज्ञानं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं पश्यति सोऽहम् आत्मज्ञानविहीनमूढाः ते पच्यन्ते नरकनिगूढाः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गेयं गीता नाम सहस्रं ध्येयं श्रीपति रूपमजस्रं नेयं सज्जना संगे चित्ता देयं दीनजयाय च वित्तं देयं दीनजनाय च वित्तं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सुखतः क्रियते रामभोगः पश्याद्हन्त शरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणं तदपि न मुञ्चति पापाचरणं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते अर्थमनर्थं भावय नित्यं नास्ति ततः सुखलेश सत्यं पुत्रादपि धनभाजां भीतिः पुत्रादपि धनभाजां भीतिः सर्वत्रैषा विहिता रीतिः सर्वत्रैषा विहिता रीतिः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते प्राणायामं प्रत्याहारं नित्यानित्यविवेकविचारं जाप्यसमेतसमाधिविधानं कुर्ववधानं महदवदानं कुर्ववधानं महदवदानं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गुरुचरणाम्बुज निर्भरभक्तः संसारार्धचिराद्भवमुक्तः
गुरुचरणाम्बुज निर्भरभक्तः संसारादचिराद्भवमुक्तः सेन्द्रियमानस नियमादेवं सेन्द्रियमानस नियमादेवं द्रक्ष्यसि निज हृदयस्थं देवं द्रक्ष्यसि निज हृदयस्थं देवं गुरुचरणाम्बुज निर्भरभक्तः संसारादचिराद्भवमुक्तः सेन्द्रियमानस नियमादेवं द्रक्ष्यसि निज हृदयस्थं देवं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति डुक्रङ्करणे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते इति श्रीमत्शङ्कर भगवत्पादाचार्य विरचित भज गोविन्दं मोहमुद्गर सम्पूर्णं। हरि ओं तत्सत्। जय श्रीमन्नारायण।